त्रैगुण्याद्भिन्नरूपं भवति हि भुवने हीनमद्योत्तमं यद् ज्ञानं श्रद्धा च कर्ता वसतिरपि सुखं कर्म चाहारभेदाः त्वक्षेत्र त्वन्निषेवादितु यदिह पुनः त्वत्परं तत्तु सर्वं प्राहुर्नैर्गुण्यनिष्ठं तदनुभजनतो मंक्षुसिद्धो भवेयं त्वय्येव नस्तचित्तः सुखमयि विचरन् सर्वचेष्टास्त्वदर्थं त्वद्भक्तैः सेव्यमानानपि चरितचरान् आश्रयन् पुण्यदेशान् दस्यौ विप्रे मृगादिष्वपि च सममतिः मुच्यमानावमानस्पर्धासूयादिदोषः सततमखिलभूतेषु सम्पूजये त्वाम् त्वद्भावो यावदेषु स्फुरति न विशदं तावदेवं ह्युपास्तिं कुर्वन्नैकात्मबोधे जडिति विकसति त्वन्मयोऽहं चरेयं त्वद्धर्मस्यास्य तावत् किमपि न भगवन् प्रस्तुतस्य प्रणाशः तस्मात् सर्वात्मनैव प्रदिश मम विभो भक्तिमार्गं मनोज्ञम् तं चैनं भक्तियोगं दृढयितुमयि मे साध्यम् आरोग्यमायुः दृष्ट्या तत्रापि सेव्यं तव चरणमहो भेषजायेव दुग्धं मार्कण्डेयो हि पूर्वं गणकनिगदित द्वादशाब्दायुरुच्चैः सेवित्वा वत्सरं त्वां तव बडनिवहैः द्रावयामास मृत्युं मार्कण्डेयश्चिरायुः सकलु पुनरपि त्वत्परपुष्पभद्रातीरे निन्ये तपस्यन् अतुलसुकरतिः षट्तु मन्वन्तराणि देवेन्द्रः सप्तमस्तं सुरयुवधिमरुन्मन्मदैर्मोहयिष्यन् योगोष्मप्लुष्यमानः न तु पुनरशगत्वज्जनं निर्जयेत् कः प्रीत्या नारायणाख्यः त्वमदनरसकः प्राप्तवान् अस्य पार्श्वं तुष्ट्या तोष्टूयमानः स तु विविधवरैः लोभितो नानुमेने द्रष्टुं मायां त्वदीयां किल पुनरवृणोद्भक्तितृप्तान्तरात्मा माया दुःखानभिज्ञः तदभिमृगयते नूनमाश्चर्यहेतोः याते त्वय्याशु वाताकुलजलजगलत् तोयपूर्णादिगूर्णत् सप्तार्णो राशिमग्ने जगति सतुचले सम्भ्रमन् वर्षकोटिः दीनप्रैक्षिष्टधूरे वडदलशयनं कञ्चिदाश्चर्यबालं त्वामेव श्यामलाङ्गं वदनसरसिजन्यस्तपादाङ्गुलीकं दृष्ट्वा त्वां हृष्टरोमा त्वरितमुपगतः स्प्रष्टुकामो मुनीन्द्रः श्वासेनान्तर्निविष्टः पुनरिकसकलं दृष्टवान् विष्टपौगं भूयोऽपि श्वासवातैः बहिरनुपतितो वीक्षितस्त्वत्कटाक्षैः मोदाताश्लेष्टुकामः त्वयि विहिततनो स्वाश्रमे प्राग्वदासीत् गौर्या सार्धं तदग्रे पुरभि तदगतः त्वत्प्रियप्रेक्षणार्थी सिद्धान्येवास्य दत्त्वा स्वयमयमजरां मृत्युदादीन् गदोऽभूत् एवं त्वत्सेवयैव स्मररिपुरपि स प्रीयते येन तस्मात् मूर्तित्रयात्मकस्त्वं ननु सकलनियन्तेति सुव्यक्तमासीत् त्र्यंशेऽस्मिन् सत्यलोके
विधिहरिपुरभित् मन्दिरान् ऊर्ध्वमूर्ध्वं तेभ्योऽभ्युर्ध्वं तु माया विकृतिविरहितो भाति वैकुण्ठलोकः तत्र त्वं कारणाम्बस्यपि पशुपकुले शुद्धसत्त्वैकरूपी सच्चिद्ब्रह्माद्वयात्मा पवनपुरपते पाहि मां सर्वरोगात् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द करारविन्देन पदारविन्दं मुखारविन्दे विनिवेशयन्तं वटस्य पत्रस्य पुटे शयानं बालं मुकुन्दं मनसा स्मरामि सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गो